जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 34, श्लोक नंबर 1। अथ चतुस्त्रिंशः सर्गः। तस्यात्तद्वचनं श्रुत्वा हनूमान् हरिपुङ्गवः दुःखाद्दुःखाभिभूतायाः सान्त्वमुत्तरमब्रवीत्। अहं रामस्य सन्देशात् देवि दूतस्तवागतः वैदेहि कुशली रामः स त्वां कौशलमब्रवीत्। यो ब्राह्ममस्त्रं वेदांश्च वेद वेदविदाम्बरः स त्वां दाशरथी रामो देवि कौशलमब्रवीत्। लक्ष्मणश्च महातेजा भर्तुस्तेऽनुचरः प्रियः कृतवाञ्छोकसन्तप्तः शिरसा तेऽभिवादनम्। सा तयोः कुशलं देवी निशम्य नरसिंहयोः प्रतिसंहृष्ट सर्वाङ्गी हनूमन्तमथाब्रवीत्। कल्याणी बत गाथेयं लौकिकी प्रतिभाति मा एति जीवन्तमानन्दो नरं वर्षशतादपि। तयोः समागमे तस्मिन् प्रीतिरुत्पादिताद्भुता परस्परेण चालापं विश्वस्तौ तौ प्रचक्रतुः। तस्या तद्वचनं श्रुत्वा हनूमान् मारुतात्मजः सीतायाः शोकतप्तायाः समीपमुपचक्रमे। यथा यथा समीपं स हनूमानुपसर्पति तथा तथा रावणं साकं सीता परिशङ्कते। अहो धिक् धिक् कृतमिदं कथितं हि यदस्य मे रूपान्तरमुपागम्य स एवायं हि रावणः। तामशोकस्य शाखां तु विमुक्ता शोककर्षिता तस्यामेवानवद्याङ्गी धरण्यां समुपाविशत्। अवन्दत महाबाहुस्ततस्तां जनकात्मजां सा चैनं भयतन्त्रस्ता भूयो नैनमुदैक्षत। तं दृष्ट्वा वन्दमानं च सीता शशिनिभानना अब्रवीत् दीर्घमुच्छ्वस्य वानरं मधुरस्वरा। मायां प्रविष्टो मायावी यदि त्वं रावणस्वयम् उत्पादयसि मे भूयस् सन्तापं तन्न शोभनम्। स्वं परित्यज्य रूपं यः परिव्राजकरूपवान् जनस्थाने मया दृष्टस्त्वं स एव हि रावणः। उपवासकृशां दीनां कामरूपनिशाचर सन्तापयसि मां भूयस् सन्तापं तन्न शोभनम्। अथवा नैतदेवं हि यन्मया परिशङ्कितं मनसो हि मम प्रीति उत्पन्ना तव दर्शनात्। यदि रामस्य दूतस्त्वमागतो भद्रमस्तु ते पृच्छामि त्वां हरिश्रेष्ठ प्रिया रामकथा हि मे। गुणान् रामस्य कथय प्रियस्य मम वानर चित्तं हरसि मे सौम्य नदीकूलं यथा रयः। अहो स्वप्नस्य सुखता याहमेव चिराहृता। प्रेषितं नाम पश्यामि राघवेण वनौकसम्। स्वप्नेऽपि यद्यहं वीरं राघवं सह लक्ष्मणं पश्येयं नावसीदेयं स्वप्नोऽपि मम मत्सरी। नाहं स्वप्नमिमं मन्ये स्वप्ने दृष्ट्वा हि वानरम्। न शक्योऽभ्युदयः प्राप्तुं प्राप्तश्चाभ्युदयो मम। किन्नु स्याच्चित्तमोहोऽयं भवेत् वा गतिस्त्रियम्। उन्मादजो विकारो वा स्यादयं मृततृष्णिका। अथवा नायमुन्मादो मोहोऽप्युन्मादलक्षणः। सम्बुद्धे चाहमात्मानमिमं चापि वनौकसम्। इत्येवं बहुधा सीता सम्प्रधार्य बलाबलम् रक्षसां कामरूपत्वान्मेनेतं राक्षसाधिपम्। एतां बुद्धिं तदा कृत्वा सीता सा तनुमध्यमा न प्रतिव्याजहाराथ वानरं जनकात्मजा। सीताया निश्चितं बुद्ध्वा हनूमान् मारुतात्मजः श्रोत्रानुकूलैर्वचनैस्तदा तां सम्प्रहर्षयन्। आदित्यैव तेजस्वी लोककान्तः शशी यथा राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा। विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः सत्यवादी मधुरवाग् देवो वाचस्पतिर्यथा। रूपवान् सुभगश्रीमान् कन्दर्प इव मूर्तिमान् स्थानक्रोधे प्रहर्ता च श्रेष्ठो लोके महारथः। बाहुच्छायामवष्टब्धो यस्य लोको महात्मनः अपक्रम्याश्रमपदान् मृगरूपेण राघवम्। शून्ये येनापनीतासि तस्य द्रक्ष्यसि तत्फलम्। अचिराद्रावणं सङ्ख्ये यो वधिष्यति वीर्यवान्। क्रोधप्रमुक्तैऋषुभिर्ज्वलद्भिरिव पावकैः तेनाहं प्रेषितो दूतस्त्वत्सकाशमिहागतः। त्वद्वियोगेन दुःखार्तः कौशलमब्रवीत्। लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः। अभिवाद्य महाबाहुः स त्वां कौशलमब्रवीत्। रामस्य च सखा देवी सुग्रीवो नाम वानरः। राजा वानरमुख्यानां स त्वां कौशलमब्रवीत्। नित्यं स्मरति ते रामः स सुग्रीवः स लक्ष्मणः। दिष्ट्या जीवसि वैदेही राक्षसी वशमागता। न चिरात् द्रक्ष्यसे रामं लक्ष्मणं च महारथम्। मध्ये वानरकोटीनां सुग्रीवं चामितौजसम्। अहं सुग्रीवसचिवो हनूमान् नाम वानरः। प्रविष्टो नगरीं लङ्कां लङ्घयित्वा महोदधिं। कृत्वा मूर्ध्नि पदन्यासं रावणस्य दुरात्मनः। त्वां द्रष्टुमुपयातोऽहं समाश्रित्य पराक्रमम्। नाहमस्ति तथा देवी यथा मामवगच्छसि। विशङ्का त्यज्यतामेषा श्रद्धत्स्व वदतो मम। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुस्त्रिंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।